श्रीपाद श्रीवल्लभ त्वं सदैवा श्रीदत्तास्मान् पाहि देवाधिदेवा भावग्राह्य क्लेशहारीन् सुकीर्ते घोरात् कष्टात् उद्धरास्मान् नमस्ते त्वं नो माता त्वं पिताप्तोऽधिपस्त्वम् त्राता योगक्षेम कृत्सद्गुरुस्त्वम् त्वं सर्वस्वं नो प्रभो विश्वमूर्ते घोरात् कष्टात् उद्धरास्मान् नमस्ते पापं तापं व्याधिमाधिं च दैन्यम् भीतिं क्लेशं त्वं हरासु त्वदन्यम् त्रातारं नो वीक्ष्य ईशास्तजूर्ते घोरात् कष्टात् उद्धरास्मान् नमस्ते नान्यस्त्राता नापि दाता न भर्ता त्वत्तो देव त्वं शरण्योकहर्ता कुर्वात्रेयानुग्रहं पूर्णराते घोरात् कष्टात् उद्धरास्मान् नमस्ते धर्मे प्रीतिं सन्मतिं देवभक्तिं सत्संगाप्तिं देहि भुक्तिं च मुक्तिं भावासक्तिं चाखिलानन्दमूर्ते घोरात् कष्टात् उद्धरास्मान् नमस्ते श्लोकपञ्चकमेतद्यो लोकमङ्गलवर्धनम् प्रपठे नियतो भक्त्या स श्रीदत्तप्रियो भवेत् इति श्रीमत्परमहंस परिव्राजकाचार्य श्रीमद्वासुदेवानन्दसरस्वती स्वामी विरचितम् घोरकष्टोद्धारणस्तोत्रम् सम्पूर्णम्।